अभिवादने अहमस्मि नारायणदत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। फ्रांस देशस्य यात्रां सम्पाद्य प्रधानमन्त्री नरेन्द्र मोदी साम्प्रतं संयुक्तराज्यामेरिकादेशे तत्र विमानपत्तनस्थले जातं प्रधानमन्त्रिणः भव्यं स्वागतं। तावत् प्रवासी भारतीयैः मोदी मोदी इति कृतः स्वागतपरः समुद्घोषः। प्रधानमन्त्रिणं नरेन्द्र मोदिनम् अथ संयुक्तराज्यामेरिकीयं राष्ट्रपतिं डोनाल्ड ट्रम्प इत्येतमन्तरा अद्य वाशिंग्टन नगरे समाचरिता स्यात् विशेषमन्त्रणा। प्रधानमन्त्री मोदी तावत् देशद्वयमध्ये व्यापक वैश्विकरणनीतिक सहभागिता संवर्धनस्य प्रकटितवान् संभावनाम्। अर्थसङ्कल्पसत्रस्य प्रथमचरणस्य अन्तिमे दिने अद्य लोकसभायाम् उपस्थापितं स्यात् नवम आयकर विधेयकं। वस्तुसेवाकर विधिषु सारल्यापादनं विधेयकस्य एतस्य स्यात् उद्देश्यम्। वक्फ इति विधेयकम् अवलम्ब्य निर्मिता संयुक्त संसदीय समितिः अद्य संसदः उभयोः सदनयोः उपस्थापयेत् प्रतिवेदनम्। तत्रैव राज्यसभायां वित्तमन्त्रिपदासीना निर्मला सीतारामणः प्रदद्यात् अर्थसङ्कल्पविषये चर्चायाः प्रत्युत्तरम्। अथ भारतेन इंग्लैंड दलविरुद्धम् एकदिवसीय श्रृङ्खलायां सप्रभुत्वं विजयः वाप्तः। इंग्लैंड दलं तृतीये एकदिवसीये द्वन्द्वे 42 धावनाङ्कैः पराजितम्। साम्प्रतं वार्ताः विस्तृतीकृताः। विदेशयात्रायाः द्वितीये चरणे फ्रांस देशस्य यात्रायाः पश्चात् प्रधानमन्त्री नरेन्द्र मोदी द्विदिनात्मिकीं यात्राम् उद्दिश्य संयुक्तराज्यामेरिकादेशस्य राजधान्यां वाशिंग्टन डीसी इत्यत्र प्राप्तवान्। तत्र हि असौ संयुक्तराज्यामेरिकादेशस्य राष्ट्रपतिना डोनाल्ड ट्रम्प इत्येतेन समं द्विपक्षस्तरीयां मन्त्रणां समाचरेत्। अत्रान्तरे क्षेत्रीयान्ताराष्ट्रियस्थितिविषयं समेत्य अनेकानि द्विपक्षीय प्रकरणानि चर्चिष्यन्ते। प्रधानमन्त्रिणः मोदिनः एतद् यात्रामाध्यमेन देशद्वयमध्ये महत्त्वपूर्णा सहभागिता इतोपि गतिं प्राप्स्यति। ध्येयम् एतत् यत् स्वीय संयुक्तराज्यामेरिकीय यात्रावधौ प्रधानमन्त्री मोदी तत्र वाणिज्यिकनेतृभिः अथ भारतीयसमुदायस्य जनैः च समं संवादमपि साधयेत्। संयुक्तराज्यामेरिकादेशस्य राष्ट्रपतिः डोनाल्ड ट्रम्प इत्येषः कथितवान् यत् रशिया देशस्य राष्ट्रपतिः व्लादिमिर पुतिन इत्येषः अथ यूक्रेन देशस्य राष्ट्रपतिः वोलोडिमिर ज़ेलेन्स्की इत्येषः च पृथक् पृथक् दूरभाषासंवादं विधाय शान्तिकामनां प्रकटितवन्तौ। तावत् ट्रम्प इत्येषः स्वीय शीर्षाधिकारिणः यूक्रेन देशे युद्धसमाप्त्यर्थं संवादं साधयितुम् आदिष्टवान्। तावत् फ्रांस देशस्य यात्रायाः अन्तिमे दिने मार्से इति नगरे पुनरपि भारत फ्रांस देशयोः सुदृढमित्रता तदा अवलोकितं गता यदा मार्से स्थलीये विमानपत्तने प्रधानमन्त्रिणे गार्ड ऑफ ऑनर इति सैन्यसम्माननं प्रदत्तं गतम्। अत्रान्तरे फ्रांस देशस्य राष्ट्रपतिः स्वयं विमानपत्तने प्रधानमन्त्रिणः स्वौ प्रस्थानिके उपस्थितः आसीत्। ध्यातव्यमस्ति यत् इतः पूर्वं मार्से इत्यत्र द्वाभ्यां नेतृभ्यां संयुक्तरूपेण नववाणिज्यदूतावासस्य उद्घाटनं विहितं। सहैव प्रधानमन्त्री मोदी इंटरनेशनल थर्मोन्यूक्लियर एक्सपेरिमेंटल रिएक्टर इत्येतस्य स्थलस्य अपि यात्रां सम्पादितवान्। वित्तमन्त्रिपदासीना निर्मला सीतारामणवर्या अद्य लोकसभायां नूतनम् आयकर विधेयकं प्रस्तोतुं सिद्धा अस्ति। विधेयकमेतत् 6 वर्षदशकपुरातनस्य आयकर विधेः स्थानं गृह्णीयात् इति अवधातव्यतथ्यम्। राज्यसभायां सम्प्रस्तुतेः परं विधेयकम् एतत् संसदः स्थायी समितिपार्श्वे विस्तृतविमर्शार्थं प्रेष्येत। प्रधानमन्त्रिणः नरेन्द्र मोदिनः नेतृत्वे केन्द्रीय मन्त्रिमण्डलेन अचिरादेव एतत् विधेयकम् अनुमोदितपूर्वमस्ति इति अवधेयास्पदम्। अथ अद्यैव वक्फ संशोधन विधेयकम् उद्दिश्य निर्मितायाः संयुक्त संसदीय समितेः अध्यक्षः जगदम्बिकापालः सम्बद्धं प्रतिवेदनं लोकसभाध्यक्षाय ओम बिरला इत्येतस्मै समर्पयेत्। समित्या 55,600 पृष्ठात्मकम् एतत् प्रतिवेदनं 38 संख्याकोपवेशनेभ्यः परं पञ्चमासेषु प्रस्तुतमस्ति इत्यपि अवधातव्यम्।
भारतस्य संसत् जगतः अद्वितीया लोकतान्त्रिकसंस्था अस्ति यत्र युगपद् विस्तृतया रीत्या भाषान्तरणसौविध्यम् उपलभ्यमानम्। हिन्द्याङ्ग्लभाषयोः अथ अन्यासु 10 भाषासु पूर्वतः युगपत् भाषान्तरणसौविध्यम् अत्र पूर्वतः उपलब्धमेव, परमधुना भाषान्तरणक्षमतायाः एतस्याः वर्धनोद्देश्येन सह 6 भाषाः पुनरपि योजिताः सन्ति, यत्र संस्कृतभाषा अन्यतमा। यद्यपि केचन संस्कृतभाषां ज्ञात्वा अज्ञात्वा अपि सदोषं स्वदेशभावं केवलं प्रदर्शयन्ति, तथापि संसदि भाषान्तरणसौविध्यप्रदानक्रमे संस्कृतभाषायाः योगः प्रशंसार्हः। वस्तुतः लोकसभाध्यक्षः ओम बिरला महोदयः एतस्मिन् विषये अचिरादेव सूचितवान्। अब हमने 6 भाषाओं में बोडो, डोगरी, मैथिली, मणिपुरी, संस्कृत और उर्दू को भी इसमें शामिल किया है। और इसी के साथ जो अतिरिक्त 16 भाषा हैं, 16 भाषाओं के अंदर भी जैसे जैसे मानव संसाधन मिल रहा है, हमारी कोशिश है कि हम साइमल्टेनियसली भाषाओं का रूपांतरण कर सकें। मैं आपको ये भी बताना चाहता हूँ, दुनिया के अंदर भारतीय की संसद ही एक लोकतांत्रिक संस्था है जो इतनी भाषाओं के अंदर भाषांतरण कर रहा है, साइमल्टेनियस कर रहा है। जब मैंने विश्व स्तर पर ये चर्चा की कि हम भारत में 22 भाषाओं के अंदर इस तरीके का प्रयास कर रहे हैं, तो सर्वथा सभी मंचों ने इसकी प्रशंसा की। और हमारा प्रयास है कि जो 22 भाषाएं जो मान्यता प्राप्त है, आने वाले समय में जैसे जैसे मानव संसाधन मिलते जाएंगे, हमारी कोशिश है कि आपके इस टेबल पे लगे से आपकी 22 भाषाओं में आप भाषांतरण को सुन पाएंगे। नवदिल्ली स्थिते कॉन्स्टिट्यूशन क्लब ऑफ इंडिया इत्यत्र वैश्विक सद्भाव संवर्धन दिशि वैदिकज्ञानभूमिकायाः अन्वेषणार्थं समर्पितः कार्यक्रमः आयोजितं गतः। वेदाः अथ विश्वशान्तिः इति विषयम् अवलम्ब्य आयोजितायाम् एतस्यां 33तमान्ताराष्ट्रियव्याख्यानशृङ्खलायां नीतिनिर्मातारः अथ विचारकाः एकत्रिताः अभवन्। ये हि खलु समाजे वेदोक्तज्ञानस्य सविशेषं प्रभावं प्रकाशितवन्तः। अत्र अवसरे डॉक्टर टोनी नाडर इत्येतेन लिखितं पुस्तकमपि लोकार्पितं गतं। कार्यक्रमे महर्षि विश्वविद्यालयस्य अन्ताराष्ट्रियाध्यक्षः अथ ट्रान्सेण्डेण्टल् मेडिटेशन् इत्यस्य ध्यानविशिष्टविधेः निदेशकः राजा लुइस अल्वारेज़ इत्येषः अपि आधुनिकसमये वेदानां ध्यानस्य च वैश्विकप्रभावम् उद्दिश्य निजविचारं संविभाजितवान्। The next revolution in science, the next revolution in society is consciousness. To use the power of consciousness to transform the life is the next revolution. Very soon this will elevate the consciousness of India, and from India to the whole world. कार्यक्रमे मुख्यातिथित्वेन महर्षि महेश योगिनः वैश्विकोत्तराधिकारी डॉक्टर टोनी नाडरः उपस्थितः आसीत्। असौ ट्रान्सेण्डेण्टल् मेडिटेशन् इति विशिष्टध्यानविधेः प्रमुखः विशेषज्ञः अस्ति, यः वेदानां ज्ञानस्य आवश्यकताम् आधुनिकशिक्षा स्वास्थ्यानुसन्धानेषु वैज्ञानिकाध्यात्मिकदृष्टिकोणपुरस्सरं स्वविचारं प्रतिपादितवान्। Veda is a science, not just a belief. And it's a science of the laws of nature. Veda by itself, in its structure and its sounds, Veda is not an objective science, it's a subjective science, which means it's a science that is discovered in consciousness. All the Vedas are ultimately based on those values. So when you take the most comprehensive Veda, the most fundamental Veda, which is Rig Veda, and you start looking at it, it will start always by defining the Rishi,
the Devata and the Chandas. मध्यप्रदेशस्य राजधान्यां केन्द्रीय संस्कृत विश्वविद्यालयस्य भोपाल परिसरेण द्विवसेषु एषु अखिल भारतीय रूपक महोत्सवः आयोज्यमानः अस्ति। गते वर्षे अनुष्ठितात् द्वितीय अखिल भारतीय रूपक महोत्सवात् पश्चात् तृतीयः अखिल भारतीय रूपक महोत्सवः एषः एतस्य मासस्य 11 दिनाङ्कतः 14 दिनाङ्कं यावत् समायोज्यमानः अस्ति, यत्र न केवलाः केन्द्रीय संस्कृत विश्वविद्यालयस्य चतुर्दिक्स्थाः परिसराः एव प्रतिभागं कुर्वन्ति, प्रत्युत देशस्थाः अनेक संस्कृत संस्थाः अपि चतुर्दिवसीये विशिष्टे संस्कृतसमायोजने स्वस्वरूपकप्रस्तुत्यनुगुणं नाट्याभिनयगतां प्रतिभां प्रदर्शयन्तः आलक्ष्यन्ते। तावत् केन्द्रीय संस्कृत विश्वविद्यालयस्य कुलपतिः प्रोफेसर श्रीनिवास वरखेडिः अथ विश्वविद्यालयस्य एतस्य एव भोपाल परिसरीयः निदेशकः प्रोफेसर रमाकान्त पाण्डेयः विशिष्टस्य अखिल भारतीय रूपक महोत्सवस्य वैशिष्ट्यविषये संस्कृतानुरागिणः तत्रापि नाट्यप्रियान् समायोजनस्थले आगन्तुं रूपकप्रस्तुतिः च समीक्षितुं निवेदितवन्तौ। अखिल भारतीय रूपक महोत्सवः भोपाल नगरे रसिकानां मध्ये प्रचलिता। सोऽयं कार्यक्रमः फेब्रुवरी मासस्य 11 दिनाङ्कात् 14 पर्यन्तं भोपाल नगरे भविता। तत्र भवतां सर्वेषां स्वागतम्। अस्माकं छात्राः नानाराज्येभ्यः अत्र आगत्य स्वप्रतिभां दर्शयन्ति, संस्कृतनाट्यानि अभिनयन्ति। भिन्न रुचिर्जनस्य बहुधाप्येकं समाराधनम्। मनोरंजन के साथ साथ संस्कृत और संस्कृति के परिज्ञान का नाटक से बढ़कर और कोई साधन नहीं है। अतः आप सब 11 से 14 फरवरी तक रवींद्र भवन के अंजनी सभागार में आयोजित इस नाट्य यज्ञ के अवश्य साक्षी बने। इंग्लैंड दल विरुद्धं क्रिकेट क्रीडायाः त्रिस्पर्धान्वितायाम् एकदिवसीय श्रृङ्खलायां द्वितीय एकदिवसीय स्पर्धा परेण विजयेन सह एव यद्यपि भारतीयदलेन श्रृङ्खला स्वायत्तीकृता, तथापि ह्यः अहमदाबादनगरस्य नरेन्द्र मोदी क्रीडाङ्गणे जातायां तृतीयैकदिवसीय स्पर्धायामपि भारतेन इंग्लैंड दल विरुद्धं 42 धावनाङ्कैः जयः अर्जितः। अथ एतस्यां श्रृङ्खलायां सर्वाः एव तिस्रः स्पर्धाः विजित्य स्वप्रभुत्वपरस्य प्रदर्शनस्य विशेषकीर्तिः सम्प्रसारिता। तावत् शुभमन गिल इत्यसौ स्पर्धा क्रीडकः अथ श्रृङ्खला क्रीडकः अपि चितङ्गतः। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।